गोपीगीत गोप्य ऊचुः जयति तेऽधिकं जन्मना व्रजः श्रयत इंदिरा शश्वदत्र हि दयति दृश्यतां दिक्षु तावकास्तवीयी धृतासवस्त्वावं विचिन्वते शरदुदाशये साधु जातसत सरसिजो दर श्रीमुषा दृशा सरसिजो दर श्रीमुषा दृशा सुरतनाथ ते शुल्कदासिका वरद निघ्नतो नेह किं वधः विषजलाप्ययाद व्याल राक्षसाद वर्षमारुताद वैद्युत्तानलात वृषमयात्मजात विश्वतोभयात वृषभते वयं रक्षिता मुहुः न खलु गोपिकानन्दनो भवान् अखिल देही नामन्तरामत्तदृक् विखन सार्थितो विश्वगुप्तये सख उदेयेवान् सात्वतां कुले विरचिता भयं वृष्णिधुर्य ते चरणमीयुषां संसृते भर्यात करसरोरुहं कान्तकामदं शिरसि धेहि नः श्रीकरग्रहं व्रजजनार्तिहं वीरयोषितां निजजनस्यमध्वंसनस्मित भज सखे भवतीडकरीः स्म नो जलरुहानन् चारु दर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनम् फणिफणार्पितं ते पदाम्बुजं कृणु कृचेषु नः कृन्धि रुच्छयम् मधुरया गिरा वल्गुवाक्यया बुधमनोयज्ञा पुष्करेक्षण विधिकरीरिमा वीर मुह्यतीर धरसि धुना प्यायस्व नः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमण्डलं श्रीमदाततं भुवि गुणन्ति ते भूरिदा जनाः प्रहसितं प्रिय प्रेमवीक्षणं विहरणं च ते ध्यानमण्डलं रहसि संविदो या हृदिस्पृशः कुहक नो मनः क्षोभयन्ति हि चलसि यद व्रजाचरयन् पशून् नलिनसुन्दरं नाथ ते पदं शिलतृणाङ्गकुरैः सीदतीत न कलिलतां मनः कान्त गच्छति दीनपरीक्षये नीलकुन्तलैर्वर्णरुहानन् बिभ्रदानृतं घनरजस्वलं दर्शयन् मुहुर्मनसि नः स्मरं वीर यच्छसि प्रणतकामदं पद्मजार्चितं धरणीमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमण नः स्तनेश्वरीपर्यादिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठु चुम्बितम् इतररागविस्मारणं
नृणां वितर वीर नस्ते धरामृतम् अटति यद भवानहि काननं त्रुटियुर्गायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्षकृद दुष्याम् पती सुतान्वय भ्रातृबान्धवानति विलङ्घ्य तेऽन्त्यच्युतागताः गतिविदस्तवोदगितमोहिताः कितवयोषितः कस्त्यजेन्निशि रहसि सविन्दं रुच्छयोदयं प्रहसितानन् प्रेमवीक्षणं बृहद्दुरुः श्रियो वीक्ष्य धामते मुहुरतिस्पृहा मुह्यन्ते मनः व्रजवनौकसां व्यक्तिरङ्ग ते वृजनहत्रयलं विश्वमण्डलं त्यजमनाक च नत्सस्पृहात्मनां व्रजन द्रुजां यन्निषूदनं यत्ते सुजातचरणाम्बुरुदहं स्तनेषु भीताः शन्येः प्रिय दधीमहि कर्कशेषु तेनाट्टवीमटसि तद व्यथते न किंस्वित कुर्पादिभ्रीर्भमति धीर्भवदायुषां नः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नामैकत्रिंशोऽध्यायः।